नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतंत्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। अद्य विचारणीयः अलंकारः वर्तते प्रतीपम। प्रतीप नामकः अलंकारः यह वर्तते तस्य लक्षणं काव्य प्रकाशे एवं कृतम्। आक्षेप उपमानस्य प्रतीपमुपमेयता तस्यैव यदि वा कल्प्या तिरस्कार निबंधनम्। उपमानस्य आक्षेपः निंदा प्रतीपालंकारः उच्यते। अथवा तस्य एव उपमानस्य एव यदि उपमेयता कल्प्या भवति, कल्पनीया भवति, उपमानम् एव यदि उपमेय रूपेण वर्ण्यते, उपमानस्य एषा उपमेयता यदा तिरस्कारस्य उपमानस्य तिरस्कारस्य निबंधनं भवति, कारणं भवति, तदापि प्रतीपालंकारः भवति। एवं प्रतीपालंकारः द्विविधः भवति। उपमानस्य आक्षेपः इति प्रथमः प्रतीपालंकारः, एवं उपमानस्य तिरस्कार हेतुः उपमेयता या वर्तते सा द्वितीयः प्रतीपालंकारः वर्तते। उपमानस्य आक्षेपः क्रियते, निंदा क्रियते, एवं विचार्य यत् उपमानेन जगति यत् कार्यं सिद्ध्यति तत् कार्यम् उपमेयम् एव साधयितुं समर्थम् अस्ति। अतः उपमानस्य सृष्टिः व्यर्था वर्तते, निष्प्रयोजना वर्तते। उपमानं किमर्थं रचितं विधात्रा, एवं विधः अभिप्रायः प्रथमे एव प्रतीपे भवति। द्वितीयः प्रतीपं भवति, द्वितीयः प्रतीपालंकारः भवति उपमानम् उपमेय रूपेण वर्ण्यते। उपमाने उपमेयता वर्ण्यते। अनेन उपमेयता वर्णनेन तस्य उपमानस्य तिरस्कारः भवति। एवं प्रतीपालंकारः यह वर्तते स द्विविधः भवति।
किंतु वृत्तौ प्रतिपाद्यते पूर्वम उच्यते अस्य धुरम उपमानस्य धुरम सुतराम उपमेयम एव ओढुम प्रौढ़म अस्ति इति कैमर्थ्येन किमर्थम उपमानं वर्तते इति कैमर्थ्येन यत् उपमानम् आक्षिप्यते निन्द्यते तदपि प्रतीपम् यदपि तस्यैव उपमानतया प्रसिद्धस्य उपमानत्वेनैव प्रसिद्धः यः वर्तते अर्थः तस्य उपमानांतर विवक्षया उपमानांतरस्य विवक्षया अनादरार्थम अनादरं सूचयितुम् उपमेय भावः यः कल्प्यते तत्प्रतीपं भवति इत्थम् उभय रूपं प्रतीपं भवति। अत्र उपमानस्य प्रतिकूलत्वं भवति। अतः अयम् अलङ्कारः उपमान प्रतिकूलवर्ती वर्तते तस्मात् प्रतीपम् इति उच्यते। उपमानम् अधिक गुणवान पदार्थः भवति यस्मिन् अधिकाः गुणाः भवन्ति तेनैव पदार्थेन स्वल्पगुणस्य पदार्थस्य सादृश्यं प्रतिपाद्यते। उत्तमेन न्यूनस्य तुलना भवति न तु न्यूनेन उत्तमस्य तुलना भवति। किंतु उत्तमस्य उपमानस्य अत्र क्वचित् न्यूनेन उपमेयेन सादृश्यं वर्ण्यते। अतः उपमानं तत्र उपमेय भावम् आसादयति। एतादृशे स्थले प्रतीपं भवति। उभयत्र उपमानस्य उपमेयता भवेत् अथवा उपमानस्य आक्षेपः भवेत्। उभयत्र उपमानस्य प्रतिकूलत्वेन वर्णनं भवति। तस्मात् अस्य अलङ्कारस्य नाम प्रतीपं वर्तते। प्रतीप शब्दस्य निर्वचनं स्वयमेव ग्रंथकारः प्रतिपादयति। उपमान प्रतिकूलवर्तित्वात् उभय रूपं प्रतीपम् उच्यते। तत्र क्रमेण उदाहरणम्। तत्र प्रथमं प्रतीपम् उदाह्रियते यत्र उपमानस्य आक्षेपः वर्ण्यते। लावण्यौकसी सप्रताप गरिमणि अग्रेसरे त्यागिनां देवत्वयवनी भरक्षम भुजे निष्पादिते वेधसा इंदुः किं घटितः किमेष विहितः पूषा किमुत्पादितं चिन्तारत्नमदो मुधैव किममि सृष्टाः कुलक्ष्मा भृतः। अत्र कस्यचित् राज्ञः विषये उच्यते। राजा लावण्यस्य ओकः वर्तते, गृहं वर्तते। लावण्यस्य ओकसि
सौंदर्यस्य गृहभूते आधारभूते राजनी सति विधात्रा इंदुः चंद्रः किमर्थं घटितः। अस्मिन् जगति कश्चन लावण्यवान् सुंदरः पदार्थः भवेत्, एतदर्थमेव विधात्रा चंद्रमाः घटितः रचितः। किंतु कविः कथयति यत् यदि लावण्यस्य सौंदर्यस्य गृहभूतः एष राजा सृष्टः, तर्हि अनेनैव विधातुः उद्देश्यं सिद्धं भवति। अतः चंद्रस्य सृष्टिः किमर्था वर्तते, किम प्रयोजना वर्तते, अर्थात वृथा वर्तते। तो हे देव, त्वयि वेधसा निष्पादिते सति रचिते सति। कीदृशे त्वयि रचिते सति? तो लावण्यौकसी त्वयि रचिते सति इंदुः विधात्रा किमर्थं घटितः। इंदुना यत् कार्यं वर्तते तत्कार्यं भवतैव साधयितुं शक्यते। अतः इंदुः निष्प्रयोजनः वर्तते। एवं प्रताप गरिमणि प्रतापेन सहिता प्रतापेन सहितः वर्तते, सप्रतापः वर्तते गरिमा। गुरुत्वं यस्य तस्मिन्, अथवा प्रतापश्च गरिमा च प्रताप गरिमाणौ। प्रताप गरिमभ्यां सह यह वर्तते स सप्रताप गरिमा तस्मिन् सप्रताप गरिमणि। अर्थात सप्रतापे सगरिमणि। हे राजन, त्वं प्रतापवान असि, तो सप्रतापे त्वयि सृष्टे सति यह पूषा वर्तते सूर्यः स किं विहितः वेधसा किमर्थं रचितः। प्रतापनार्थम एव सूर्यस्य सृष्टिः विधात्रा कृता। किंतु त्वमेव प्रताप करणे प्रताप धारणे समर्थः। शत्रून् त्वमेव प्रतापयसि। एवं प्रतापवान् त्वं यदि विधात्रा सृष्टः, तर्हि प्रश्नः भवति प्रतापवान् पुनः सूर्यः किमर्थं सृष्टः। यथा कस्यचित् कुकवेः काव्ये पुनरुक्ति दोषः भवति, तथैव जगत् रूपस्य काव्यस्य कर्तुः कवेः ब्रह्मणः अपि पुनरुक्तत्वदोषः वर्तते जगत् रूपे काव्ये। यदि प्रतापवान् भवान् सृष्टः, तदा प्रतापवान् पूषा किमर्थं विधात्रा विहितः। पुनः गुरुत्ववान्
गौरववान गौरवशाली भवान यदि रचितः तदा विधात्रा कुलक्षमाभृतः किमर्थं सृष्टाः। एवं अत्र भावः यदि लावण्यवान् त्वं सृष्टः तर्हि इन्दोः सृष्टिः वृथा वर्तते। यदि प्रतापवान् त्वं सृष्टः तदा पूष्णः सूर्यस्य सृष्टिः वृथा वर्तते। एवं त्यागिनाम् अग्रेसरे त्यागिनां दानशीलानाम् अग्रेसरः श्रेष्ठः यदि भवान् सृष्टः तदा चिंतामणिः मुधा एव उत्पादितं विधात्रा। याचकस्य चिंतितम् अर्थं यद रत्नं ददाति तत् चिंतारत्नम् उच्यते। चिंतामणिः उच्यते। चिंतामणेः कार्यं वर्तते याचकेभ्यः चिंतितस्य अभीष्टस्य पदार्थस्य दानम्। अभीष्ट पदार्थ दानं तु भवता एव क्रियते। भवान् त्यागिनाम् अग्रेसरः वर्तते। अतः दानशौण्डे त्वयि सृष्टे सति चिंतारत्नस्य सृष्टिः उत्पादनं मुधा वर्तते। एवं यदि तव भुजः एव पृथ्वीभारस्य धारणे क्षमः वर्तते तर्हि कुलक्ष्माभृतः कुलपर्वताः अमी कुलपर्वताः किमर्थं सृष्टाः। कुलपर्वत नाम्ना सप्तपर्वताः उच्यन्ते। महेन्द्रः, मलयः, सह्यः, सूक्तिमान्, ऋक्षपर्वतः, विन्ध्यः, पारियात्रश्च। एते सप्तपर्वताः भूधराः उच्यन्ते। भूमेः धारणाय एते सप्तकुलपर्वताः सृष्टाः। अतः भूमिधारणं यदि तव भुजः एव करोति तर्हि एषां कुलपर्वतानां सृष्टिः व्यर्था वर्तते। एवं पद्यस्य अर्थः भवति हे देव हे राजन् लावण्यौकसी लावण्यस्य सौन्दर्यस्य गृहभूते आश्रयभूते सप्रताप गरिमणि प्रतापेन गरिम्ना च युक्ते अथवा प्रतापस्य गरिमा सप्रताप गरिमा षष्ठी तत्पुरुषः समासः। तदनन्तरं बहुव्रीहि तो प्रतापस्य गरिमा यस्मिन् वर्तते सप्रताप गरिमणि त्यागिनां दानशीलानां अग्रेसरे श्रेष्ठे अवनीभरत क्षमभुजे अवन्याः
भरस्य अतिशयस्य भारस्य धारणे क्षमः वर्तते समर्थः वर्तते भुजः जस्य तादृशे त्वयि वेधसा निष्पादिते सति सृष्टे सति वेधसा इंदुः किं घटितः एष पूषा किं विहितः एवं अधः चिन्तारत्नम् इदं चिन्तारत्नं चिन्तामणिः किमर्थम् उत्पादितः उत्पादितम् एवं च पृथ्वी धारणाय अमी कुलक्ष्माभृतः कुलपर्वताः किमर्थं सृष्टाः। अत्र लावण्योकसः राज्ञः उपमानम् इंदुः भवितुम् अर्हति। सौंदर्ये इंदुः अधिक गुणः एवं प्रतापे पूषा अधिक गुणत्वात् उपमानम् एवं चिन्तारत्नम् अपि त्यागशालिनः राज्ञः अपेक्षया अधिक गुणवत्वात् उपमानं वर्तते। एवं पृथ्वी धारणात् राज्ञः भुजात् कुलपर्वताः अधिक गुणवन्तः सन्ति इति तु वास्तवी स्थितिः अस्ति। किन्तु अत्र उपमेयस्यैव उत्कर्षं प्रतिपादयितुम् एतादृशे उपमेये राजनि सति इंदु प्रभृतयः उपमानभूताः पदार्थाः व्यर्थाः सन्ति इति कवेः अभिप्रायः। एवं उपमानस्य अत्र आक्षेपः कृतः। उपमानस्य यत् यत् कार्यम् अत्र वर्णितानां चतुर्णाम् उपमानानां यत् यत् कार्यं वर्तते तत् तत् कार्यं राज्ञा एव कर्तुं शक्यते। अतः अत्र प्रथमः प्रतीपालंकारः वर्तते। एवं अत्र इंदु पूष चिंतारत्न कुलपर्वतानां लोके प्रसिद्धानां उपमानानां आक्षेपः किं किम् इति पदप्रयोगेन कृतः। इत्थं यत्र एवं वर्ण्यते यत् अयमेव पदार्थः तत्कार्यं कर्तुं समर्थः, अतः तत्सदृशः अन्यः पदार्थः किमर्थं सृष्टः। अर्थात उपमेय पदार्थः एव उपमानस्य सर्वं प्रयोजनं साधयितुं समर्थः वर्तते। अतः उपमानस्य सृष्टिः व्यर्था वर्तते। एतादृक् वर्णने प्रतीपालंकारः भवति। द्वितीयं प्रतीपं प्रतिपाद्यते तत्र प्राकृतग्राथा अस्ति ये एहि इत्यादि। द्वितीये प्रतीपे किं भवति, उपमानत्वेन यः प्रसिद्धः पदार्थः स उपमेय रूपेण वर्ण्यते। तत्र प्राकृतगाथायाः संस्कृतच्छाया वर्तते अयि एहि तावत् सुंदरी कर्णं दत्वा शृणुस्व वचनीयम्
तव मुखेन कृशोदरी चंद्र उपमीयते जनेन। अत्र कश्चित् कथयति कि हे सुंदरी, त्वं करणं दत्वा ध्यानेन स्वविषयकं वचनीयं शृणु। स्वविषयकं किमपि निंदनीयं गर्हणीयं शृणु। यत् हे कृशोदरी, कृशम उदरम यस्याः सा हे कृशोदरी, चंद्रः यः वर्तते स तव मुखेन उपमीयते। चंद्रे तव मुखस्य सादृश्यं वर्ण्यते, अर्थात चंद्रः तव मुखम इव अस्ति। अत्र कविः वक्तुम् इच्छति यत् मुखं यत् वर्तते तत् मुखम् अतीव सौंदर्यवत्तया अद्वितीयं वर्तते। तस्य उपमा केनचित् अन्येन पदार्थेन दातुं न शक्यते, किन्तु केनचित् मूर्खेण अनुपमेयस्य तव मुखस्य उपमा चंद्रेण दत्ता। तर्हि एतत् वचनीयं वर्तते। अनेन तव मुखस्य अद्वितीयता या वर्तते सा अप्रख्यापिता भवति। अतः वचनीयम् इदं वर्तते। प्रसिद्धम् इदं वर्तते कस्याश्चित् नायिकायाः मुखं चंद्रवत उच्यते लोके। प्रसिद्धेन अप्रसिद्धस्य उपमा दीयते। अतः चंद्रेण मुखस्य उपमा सम्यक् अस्ति, किन्तु अप्रसिद्धेन मुखेन चंद्रस्य उपमा अत्र उचिता नास्ति। यः येन पदार्थेन उपमानेन भाव्यं तेन पदार्थेन अत्र उपमेयेन भूतम्। एवं अत्र प्रसिद्धस्य चंद्र पदार्थस्य मुखरूपस्य पदार्थस्य उपमेयत्वेन वर्णनं वर्तते। यत् उपमानं वर्तते तस्य उपमेयत्वेन वर्णनं न्यूनीकरणम् अस्ति। अतः अत्र चंद्रस्य उपमेयीकरणेन तस्य तिरस्कारः प्रतीयते, निंदा प्रतीयते। अत्र मुखस्य चंद्रेण दीयमाना मुखेन चंद्रे दीयमाना या उपमा वर्तते सा उपमा वस्तुतः सिद्धा न भवति। उपमितेः निष्पत्तिः न भवति। उपमितेः निष्पत्तिः सिद्धिः वस्तुतः तत्रैव भवति यत्र प्रसिद्धेन उत्तम गुणेन अप्रसिद्धस्य ततो न्यून गुणस्य उपमा दीयते। अत्र मुखस्य वस्तुतः चंद्रापेक्षया स्वल्पगुणत्वात् चंद्रस्य च ततः अधिकगुणवत्वात् उपमितेः निष्पत्तिः न भवति, सिद्धि न भवति। एवं यत्र उपमानस्य उपमेयता कल्प्यते
तत्र द्विधा स्थितिः भवति। क्वचित् उपमिति क्रियायाः सिद्धिः न भवति, क्वचित् सिद्धि भवत्यपि तथापि उपमानस्य वस्तुतः तिरस्कारः गम्यते। अत्र उच्यते अत्र मुखेन उपमीयमानस्य शशिनः स्वल्पतरगुणत्वात् उपमित्यनिष्पत्त्या वनिज्यम् अर्थात वचनीयम् इति वचनीयपदेन अभिव्यङ्ग्यः तिरस्कारः भवति। अर्थात चन्द्रः वराकः वर्तते, स चन्द्रः तव मुखेन उपमातुं न शक्यते, तो मुखेन एष न्यूनगुणः चन्द्रः उपमीयते इति चन्द्रस्य तिरस्कारः अत्र भवति। तो वचनीय पदेन नायिका विषयक वचनीय पदेन अत्र चन्द्रस्य तिरस्कारः प्रतीयते। कवि विवक्षति यत् तव मुखं केनचिदपि पदार्थेन समीकर्तुं योग्यं नास्ति, अद्वितीयं वर्तते, अति सौन्दर्यवत् वर्तते, किन्तु केनचित् मूर्खेण तव मुखस्य उपमा चन्द्रेण तव मुखस्य कि तव मुखेन चन्द्रस्य उपमा यत्र दत्ता वर्णिता। कुत्रचित् उपमिति क्रिया निष्पन्ना एव भवति, सिद्धा एव भवति, तदापि अनादरस्य कारणं सा भवति। यथा गर्वम् असंवाह्यमिमं लोचनयुगलेन किं वहसि मुग्धे, काचित् कथयति कश्चित् वा कथयति हे मुग्धे त्वं तादृशं गर्वं धारयसि यः गर्वः असंवाह्यः वर्तते, सम्यक् रूपेण वोढुं योग्यः नास्ति, तर्हि असंवहनीयः यः गर्वः त्वं लोचनयुगेन किं वहसि धारयसि, लोचन जुगल रूपेण हेतुना किं धारयसि। अर्थात नायिका या वर्तते तस्याः नयने अतीव सुंदरे स्तः, अतः लोचन जुगलेन नयन जुगलेन सा गर्वं धारयति यत् मल्लोचन सदृशं किमपि वस्तु अस्मिन् संसारे नास्ति, मदीयं लोचन युगलम् अनुपमेयं वर्तते। तो अद्वितीयेन लोचन युगलेन सा गर्विता वर्तते और गर्वस्य एतावान् भारः तस्यां वर्तते यः संवाह्यः नास्ति, ओढुं शक्यः नास्ति। अतः नायकः वदति लोचन युगलेन एतादृशं गर्वं त्वं किं धारयसि, यतो हि सन्ति दृशानि दिशि दिशि सरः सुननि नलिनी नील नलिनानि, प्रतिदिशं नील नलिनानि सन्ति, नील कमलानि सन्ति, ईदृशानि एव तानि नील कमलानि सन्ति। अर्थात तव लोचन जुगलेन तुल्यानि
नीलकमलानि सन्ति तव लोचन जुगलस्य सादृश्यं नीलकमलेषु अस्ति अतः एतादृशं गर्वं त्वं न धारय। अत्र लोचन जुगलम अप्रसिद्धम नीलकमलानि प्रसिद्धानि तानि उपमानानि सन्ति। अत्र लोचन जुगलेन नीलनलिनानां यत् वर्तते सादृश्यं तत्र तत्सादृश्यं सिद्धं वर्तते, लोके प्रसिद्धं अस्ति। किंतु लोचन जुगलं यत् उपमेयं वर्तते पूर्वार्धे उत्तरार्धे उत्तम ईदृशानि नीलनलिनानि सन्ति, अर्थात तव लोचन जुगल सदृशानि नीलकमलानि सन्ति। अत्र ईदृशानि इति कथनेन लोचन जुगलं यत् वर्तते उपमेयं तस्य उपमेयस्य सदृशानि उपमेयेन सदृशानि नीलनलिनानि अत्र कथितानि। एवं नीलनलिनानाम् अत्र लोचनजुगलस्य उपमेयीकरणं वर्तते। अत्र नीलनलिनानां नीलकमलानां प्रसिद्धानाम् उपमानानां लोचनजुगलस्य उपमानत्वं वर्णितम्। अतः अत्र उपमानस्य अत्र यह उपमेयीकरणम् एव उत्पलानाम् अनादरः। अत्र उक्तं वर्तते यत् नीलनलिनानाम् अत्र उपमेयीकरणम् अस्ति, अतः उत्पलानां कमलानाम् अनादरः वर्तते। एवं अनया एव रीत्या कश्चित् अन्यदपि प्रतीपं ग्राह्यं यत्र कश्चित् पदार्थः क्वचिदपि उपमानस्य भावम् उपमानतां प्राप्तुं योग्यः नास्ति। यः कश्चित् पदार्थः पूर्वम् उपमानतां न अनुभूतवान् तस्य पदार्थस्य तत्र तत्कल्पनायां प्रतीपं भवति इति तत्र उदाह्रियते। अहमेव गुरुः सुदारुणानाम् इति हालाहल तातमास्मदृप्यः ननु सन्ति भवादृशानि भूयो भुवनेऽस्मिन् वचनानि दुर्जनानाम्। अत्र हालाहल नामकं यत् विषं वर्तते तत् अतीव दर्पितम् अस्ति, यत् मत्सदृशं लोके अस्मिन् किमपि नास्ति। अतः हालाहल पदार्थं प्रति कश्चित् वदति कि हे तात, हे पितः हालाहल, त्वं मास्मदृप्यः, त्वं दर्पं न कुरु। एवं विचार्य न दर्पं कुरु यत् अहमेव सुदारुणानां कष्टदायकानां मध्ये अहमेव गुरुः अस्मि।
मत्तः कश्चिदपि पदार्थः दारुणः नास्ति इति दर्पः त्वया न कार्यः। यतो हि तव सदृशानि दुर्जनानां वचनानि अस्मिन् जगति अस्मिन् भुवने सन्ति। अत्र हालाहलस्य उपमानत्वम् अत्र वर्णितम्। हालाहल नामकं विषं यत् पूर्वं क्वचिदपि पूर्वं हालाहल नामकं विषं उपमान भावम् अपि नानुभूतवान्। उपमानता यत्र न क्वचित् अनुभूता, किन्तु यत्र कल्पितं यत् हालाहल पदार्थः उपमानं भवितुम् अर्हति केषां तर्हि दुर्जनानां यानि वचनानि सन्ति तेषाम् उपमानत्वं भवितुम् अर्हति हालाहल पदार्थे। तदैव अत्र उच्यते अत्र हालाहलस्य उपमानत्वम् असंभाव्यमेव उपनिबद्धम् अस्ति। एवं काव्य प्रकाशे यह प्रतीपालंकारः निरूपितः तस्य अयमेव निष्कर्षः वक्तुं शक्यते यत् उपमानस्य निंदा प्रथमः प्रतीपालंकारः अस्ति। उपमानस्य निंदा एतदर्थम् एव क्रियते यत् उपमानेन यत् प्रयोजनं सिद्ध्यति तत् प्रयोजनं साधयितुम् उपमेयम् एव समर्थं भवति। पुनः उच्यते तस्य एव उपमानस्य यत्र उपमेयता कल्प्यते, यत्र उपमान पदार्थः उपमेय रूपेण वर्ण्यते। यह पदार्थः उपमान पदं प्राप्तवान्, उन्नतं पदं प्राप्तवान्, तस्य उपमेय पदे स्थापनं तस्य तिरस्काराय भवति। उन्नतं पदं यह प्राप्नोति तस्य पुनः स्थापनं यदा न्यूने पदे भवति तदा तस्य तिरस्कारः भवति इति लोकसिद्धं वर्तते। तथैव अत्र द्वितीये प्रतीपे किं भवति यत् उपमान पदम् आरूढ़ः यः पदार्थः स उपमेय पदे अत्र स्थाप्यते, उपमेय रूपेण वर्ण्यते। एवं उपमानस्य उपमेयता तस्य तिरस्कारस्य कारणं भवति। अत्रापि द्वितीये प्रतीपे क्वचित् उपमिति क्रियायाः अनिष्पत्तिः भवति, क्वचिच्च उपमिति क्रियायाः निष्पत्तिः भवति। तत्र उपमिति क्रियायाः अनिष्पत्तिः यत्र वर्तते तस्य उदाहरणं ये एहि दाव सुंदरी इति प्राकृत गाथा दत्ता। अत्र मुखेन उपमीयमानस्य शशिनः स्वल्पतर गुणत्वात्
उपमितेः अनिष्पत्तिः भवति, क्वचित् च उपमितेः निष्पत्तिः भवति। तस्य उदाहरणं दत्तं गर्वमसंवाह्यमिमम् इति पद्यं दत्तम्। अत्र कारिकायां तस्य एव इति पदेन उपमानस्य उपमेयता यत्र वर्ण्यते तत्र द्वितीयं प्रतीपं भवति इति सामान्येन उक्तम्। अत्र उपमेयता इति पदं यत् वर्तते तत् उपलक्षणं वर्तते उपमानतायाः अपि। यत् किंचित् उपमानं कस्यचिदपि पदार्थविशेषस्य उपमान भावं न अनुभूतवत् नान्वभवत् तस्य पदार्थस्य पुनः असंभाव्यमानं यत् उपमानत्वं तस्य वर्णनम् अपि प्रतीपं भवति। एवं उपमानस्य उपमानत्वम् अपि कीदृशस्य उपमानस्य यः उपमान पदार्थः क्वचिदपि दर्पेण उपमान भावं नानुभूतवान्। उपमान भावः उपमाने तदेव संभवति यदा तस्य सादृश्यं क्वचित् वर्ण्यते। अतः सादृश्य वर्णनेन तस्य उपमानता प्रतिपाद्यते। एवं प्रतीपालंकारः विचारितः काव्यप्रकाशे।